अथ श्रीमद् अष्टावक्र गीता अष्टावक्र जनक संवादः प्रथम प्रकरणम् तृतीय सूत्रम् न पृथ्वी न जलम् न अग्निर्न वा भावन ईशाम् साक्षीणमात्मानम् चित्रूपं पिथिमुक्तये राज्ञजनकस्य प्रथम प्रश्न अस्ति ज्ञानं कथं संजायते अष्टावक्रज्ञानस्य अनिवार्यत्वं वैराग्यम् इति अस्य व्याख्यानस्य अनन्तरं जनकः निजस्य स्वरूपबोधं कारयति सः वदति यत् मनुष्यः न केवलं शरीरम् अपि तु सः चैतन्य आत्मा आत्मा हि मनुष्यस्य वास्तविकस्वरूपं संसूचयति सः सम्राट् इदं शरीरं मनः बुद्धिः इत्यादीनां भृत्यः एव ये तस्य आदेशेन कार्यं कुर्वन्ति अस्य कारणमस्ति शरीरं स्थूलम् अतः तस्य प्रत्यक्षबोधः भवति आत्मा सूक्ष्मः यस्य ज्ञानाभावात् इत्थं भ्रान्तिः सञ्जायते अहं शरीरम् इति चिन्तनं हि अज्ञानता अष्टावक्रः अस्य भ्रान्तिनिराकरणार्थं कथयति यत् त्वं पृथ्वी जलम् अग्निः वायुः आकाशः अस्मिन् पञ्चतत्त्वेन इदं पञ्चतत्त्वनिर्मितं भौतिकं शरीरं नास्ति इदं पञ्चतत्त्वं हि भौतिकम् अनित्यं नाशयोग्यं मृत्युः पश्चात् नष्टं भविष्यति मरन्तु मनुष्यः पुनः जीवितसन् तिष्ठति मृत्युः पश्चात् भविष्यति यात्रां च करिष्यति शरीरं पुरातनवस्त्रं परित्यज्य नूतनवस्त्रं धरयिष्यति इदं शरीरं न तु तव वस्त्रं त्वं तस्मात् भिन्नः इदं शरीरं भौतिकपदार्थैः निर्मितं त्वं न हि गृहं परन्तु यस्मिन् गृहे तिष्ठति स त्वं तस्य गृहस्य स्वामी सन् तिष्ठति त्वं हि तस्मिन् निवसन् चैतन्यस्वरूपम् एव भौतिकजगतः आधार साक्षी वा अयं चैतन्यः आत्मानं भौतिकशरीरम् इति कल्पनं भोजनमभ्यास बहुजन्म अभ्यासकारणात् मनसि आयाति इदं तु भ्रान्तिः इत्यस्य कारणं भवति तां भ्रान्तिं दूरीकृत्य आत्मानं चैतन्यम् इति चिन्तयतु इदं हि ज्ञानम् आत्मज्ञानं वा यदि त्वम् अस्य दृश्यप्रपञ्चस्य साक्षी द्रष्टा च भविष्यति तेन तव आत्मबोधः भविष्यति इदं हि सूत्रं यत् धारयित्वा वयम् अग्रे सरिष्यामः तर्हि साधनायाः आवश्यकता न भविष्यति वयं कथयाम च शरीरं मम बुद्धिः मम इत्यादयः तर्हि सो अहं कः एतत्तु निश्चितं यत् अहं तस्मात् भिन्नः अतः वयं वदामः इदं मम अन्यथा मम इति कथं कथयितुं पार्यते यत् मम तत् अहम् इति अनेन सह सम्मिल्य तिष्ठति तस्य अहङ्कारस्य त्यागं यदि वयं करिष्यामः तर्हि अवशिष्टस्वरूपं हि भवति आत्मतत्त्वम् अस्य ज्ञानात् अनन्तरं सर्वाणि विजातीयतत्त्वानि भिन्नानि इति प्रतीतानि भविष्यति इदं हि आत्मज्ञानं महर्षि अष्टावक्रः राजानं जनकम् आत्मबोध इति कारणात् अनन्तरम् अकथयत् तत् जनकस्य द्वितीयः प्रश्नः आसीत् मुक्ति कथं भवति इति वन्दे श्रीगुरुपरम्पराम् ॐ